अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अथ कतरदेशस्य अमीरपदासीनस्य शेख तमीम बिन हमद अल सानी इत्येतस्य अद्य भवेत् मेलनं। नेतृद्वयं द्विपक्षीयसम्बन्धेषु कुर्यात् विचारम्। द्विदिनात्मिकीं यात्रामुद्दिश्य भारतमागतः कतरदेशस्य अमीर इति पदासीनः। देशस्य अग्रिमः मुख्यनिर्वाचनायुक्तः भवेत् ज्ञानेशकुमारः। अद्य सेवानिवृत्तिं प्राप्यमाणस्य वर्तमानमुख्यनिर्वाचनायुक्तस्य राजीवकुमारस्य स्थानं प्राप्नुयात् असौ। तावत् डॉक्टर विवेकः जोशी नियुक्तं गतः नूतनः निर्वाचनायुक्तः। जम्मूकश्मीरे नवापराधिकविधीनां कार्यान्वयनस्य समीक्षां कुर्यात् केन्द्रीयगृहमन्त्री अमितशाहः। अत्रान्तरे उपराज्यपालः अथ मुख्यमन्त्री अपि उपस्थितौ भवेताम्। दिल्ल्यां भाजपा इति प्रशासनस्य शपथग्रहणसमारोहस्य सज्जताः सजवं प्रवर्तमानाः। सहयोगिभिः नेतृभिः सह अद्य प्राप्नुयात् रामलीलाप्राङ्गणं प्रदेशाध्यक्षः वीरेन्द्रसचदेवः। तावत् श्वः भवेत् मुख्यमन्त्रिणः नामोद्घोषणम्। हिमपातगतेन दुस्थितिकारणेन टोरंटो पियर्सन इति विमानपत्तनस्थले दुर्घटनाग्रस्तं जातं डेल्टा एयरलाइन्स इति समवायस्य विमानम्। 18 जनाः व्रणिताः, त्रयाणां स्थितिः गभीरा। अथ वार्ताः विस्तरेण। कतर राष्ट्रस्य अमीर इति पदासीनः शेख तमीम बिन हमद अल सानी इत्यसौ भारतस्य द्विदिवसीययात्राक्रमे नवदिल्लीं प्राप्तवान्। प्रधानमन्त्री नरेन्द्र मोदी स्वयं विमानपत्तने तदीयं भव्यस्वागतं कृतवान्। कलाकाराः अपि अतिथिनेतुः अथ तदीयप्रतिनिधिमण्डलस्य स्वागतं परम्परायाः अनुसारम् अकुर्वन्। कतरराष्ट्रीये उच्चस्तरीये प्रतिनिधिमण्डले मन्त्रिणं वरिष्ठाधिकारिणः समेत्य एकं व्यापारीदलम् अपि सम्मिलितमस्ति। अद्य तावत् नवदिल्लीस्थिते हैदराबाद हाउस इत्यत्र कतरराष्ट्रस्य अमीरपदासीनः प्रधानमन्त्रिणा नरेन्द्रमोदिना सह द्विपक्षीयम् उपवेशनं कुर्यात्। उपवेशने द्विपक्षीयसहयोगार्थं जातायाः प्रगतेः समीक्षणस्य सम्भावना अस्ति। अवधेयं यत् कतरराष्ट्रस्य अमीरपदासीनस्य एषा भारतदेशीया द्वितीया राजकीययात्रा अस्ति इति। विदेशमन्त्री डॉक्टर एस जयशंकरः कतरदेशस्य अमीरपदासीनं शेख हमीम बिन हमद अल सानी इत्यमुं नवदिल्ल्यां मिलितवान्। ततः परं जयशंकरः एक्स इत्याख्ये अन्तर्जालपटले लिखितवान् यत् नवदिल्ल्यां राजकीययात्राम् उद्दिश्य आगतस्य कतरदेशस्य अमीरपदासीनं तमीम बिन हमद इत्यमुं मिलित्वा सम्मानितम् अनुभवामि। अनेकेषु क्षेत्रेषु सहयोगसमेधनम् उद्दिश्य प्रदत्तस्य तदीयमार्गदर्शनस्य विदेशमन्त्रिणा प्रशंसा कृता। अथ तेन आशा प्रकटिता यत् प्रधानमन्त्रिणा नरेन्द्रमोदिना समं तदीयसंवादेन देशयोः मित्रता इतोपि सुदृढः भविष्यति इति। केन्द्रीयगृहमन्त्री अमितशाहः अद्य जम्मूकश्मीरे नवापराधिकविधीनां कार्यान्वयनगतायाः स्थितेः समीक्षां कुर्यात्। उपराज्यपालस्य मनोज सिन्हा इत्येतस्य, मुख्यमन्त्रिणः उमर अब्दुल्ला इत्येतस्य च उपस्थितौ अमितशाहः नॉर्थ ब्लॉक इत्यत्र एतां समीक्षां कुर्यात्। ध्येयं यत् इतः पूर्वं गृहमन्त्री अमितशाहः उत्तरप्रदेश, हरियाणोत्तराखण्ड, मध्यप्रदेश, गुजरात सहितेषु अनेकेषु राज्येषु नवापराधिकविधीनां कार्यान्वयनस्थितेः समीक्षां कृतवान्। भारतस्य मुख्यनिर्वाचनायुक्तरूपेण निर्वाचनायुक्तस्य ज्ञानेशकुमारस्य नियुक्तिः कृता अस्ति। असौ राजीवकुमारस्य स्थाने दायित्वं स्वीकुर्यात्। अवधेयं यत् ज्ञानेशकुमारः 88-90-तमवर्षस्य
केरल कैडर इत्यस्य भारतीय प्रशासनिक सेवाधिकारी अस्ति। ज्ञानेशकुमारः तावत् निर्वाचनायुक्तानां नियुक्तिसम्बन्धेन नूतनविधिना नियुक्तः प्रथमः मुख्यः निर्वाचनायुक्तः अस्ति इति। तावत् अनेन सहैव 89-नवदशशततमवर्षस्य भारतीय प्रशासनिक सेवाधिकारी डॉक्टर विवेक जोशी निर्वाचनायुक्तरूपेण नियुक्तः अस्ति। ध्येयं यत् राष्ट्रपतिपदासीना द्रौपदी मुर्मुः निर्वाचनायुक्तद्वयस्य नियुक्तिं कृतवती। प्रधानमंत्री फसल बीमा इत्येतस्याः योजनायाः 9 वर्षाणि प्रपूर्णतां गतानि। प्रधानमन्त्रिणा नरेन्द्रमोदिना 16-2000तमे वर्षे समारब्धा एषा योजना सस्येभ्यः प्राकृतिकापदातः जायमानां क्षतिं विरुध्य सुरक्षाम् उपलम्भयति। अनया योजनया न केवलं कृषकाणाम् अर्जनक्रमे स्थिरता समायाति, प्रत्युत एषा योजना कृषकेभ्यः नवपद्धत्या कृषिकार्याणां सम्पादनार्थम् अपि प्रोत्साहयति। अवधेयं यत् फसल बीमा इत्येतस्याः इत्येतां योजनामुद्दिश्य हिमपातेन शुष्कताकारणेन जलौघसन्निभादिभिः च प्राकृतिकापदाकारणैः पीडितेभ्यः कृषकेभ्यः वित्तीयसहायता प्रदानमस्ति इति। राष्ट्रीय स्वयंसेवक संघस्य प्रमुखः मोहन भागवतः पश्चिमबङ्गालराज्यस्य स्वयात्राक्रमे स्वयंसेवकसमुपेतां जनसभां सम्बोधितवान्। असौ तत्र जनसभायां प्रत्यपादयत् यत् संघस्य उद्देश्यं समाजस्य सङ्घटनमात्रमस्ति। वस्तुतः भारतं भूगोलमात्रं न हि, प्रत्युत भारतं स्वभावः प्रकृतिः एव वा इति। संघ संपूर्ण हिंदू समाज का संगठन करना चाहता। हिंदू समाज का संगठन क्यों? क्योंकि इस देश का उत्तरदायी समाज हिंदू समाज है। भारतवर्ष एक भूगोल नहीं है केवल। भूगोल तो छोटा बड़ा होते रहता है, परंतु भारत तब कहा जाता है जब उसका एक स्वभाव होता है। वो स्वभाव क्या है? विश्व की विविधता को स्वीकार करके हिंदू चलता है। सभी की अपनी अपनी विशिष्टताएं होती है। हिंदू जानता है कि ये विशिष्टताएं जिस एक सत्य का आविष्कार है वो सत्य एक ही है। प्रसार भारत्याः अध्यक्षः नवनीत कुमार सहगल इत्यसौ जयपुरस्थितस्य दूरदर्शनकेन्द्रस्य अनतिचिरं निरीक्षणं कृतवान्। तत्रैव असौ एक पेड़ मां के नाम इत्याख्यस्य अभियानस्य अन्तर्गतं पादपापरोपणं कृतवान्। ततश्च अधिकारिभिः सह उपवेशनं विधाय दूरदर्शनकेन्द्रीयकार्यजातविवरणं, प्रतिस्पन्दनानि, सञ्चालनप्रक्रियाः च ज्ञातवान्। एतस्मिन् अवसरे तेनोक्तं लोकसेवाप्रसारकत्वेन अस्माकीनं दायित्वम् एतत् यत् वयं राष्ट्रियान्ताराष्ट्रियप्रकरणानि समेत्य सामयिकप्रकरणानां ज्ञानं महिलाभ्यः, युवभ्यः किं वा साधारणजनेभ्यः प्रसारयेम इति। तदनुसारेण प्रसारभारत्याः उद्देश्यमस्ति प्रसार्यमाणानां कार्यक्रमाणां प्रस्तुतिः रुचिकरी स्यात्, यया अधिकाधिकं जनाः कार्यक्रमैः सम्पृक्ताः भवेयुः इति। प्रसार भारती ये प्रयास कर रहा है कि हमारा जो एज ए स्वतंत्र हम जो राष्ट्रीय ब्रॉडकास्टर हैं, नेशनल ब्रॉडकास्टर हैं, उस हिसाब से हम आम जन तक सही और सच्ची खबरें, सामयिक जानकारी, ज्ञान विज्ञान, विशेष वर्ग, महिला, युवा, किसान, इन सब के क्षेत्रों में ये कैसे तरक्की हो सकती है उसके बारे में जानकारी देना। हमारा प्रयास ये है कि ये सभी जो ऐसे कार्यक्रम हैं उनको और रुचिकर कैसे बनाया जाए। अथ महाकुंभ संबद्धा वार्ता। तीर्थराजे प्रयागराजे महाकुंभ समायोजनमयी भव्यता दिव्यता च संसारस्य सर्वेभ्यः भक्तेभ्यः
भृशम् आकर्षणकरी सिद्ध्यति। अत एव संसारस्य प्रत्येककोणतः प्रयागराजीये पवित्रसङ्गमतटे पवित्रावगाहनं विधातुम् अधिकाधिकसङ्ख्यायां श्रद्धालवः सन्ततम् आगच्छन्तः सन्ति। साम्प्रतं यावत् सम्पादितपुण्यावगाहनानां श्रद्धालुजनानां संख्या 54 कोट्यधिका जाता इति। संसारस्य बृहत्तमे आध्यात्मिके सांस्कृतिके च समायोजनस्वरूपे महाकुम्भे देशविदेशेभ्यः कोटिशः श्रद्धालवः प्रयागराजं प्राप्नुवन्ति। वस्तुतः महाकुम्भः सनातन्याः सभ्यतायाः संस्कृतेः किं वा अस्मदीयदर्शनस्य अस्माकं शाश्वतपरम्पराणां च जीवत्स्वरूपं स्वस्मिन् समाविशति। एतस्मिन्नेव क्रमे केन्द्रीयशिक्षामन्त्री धर्मेन्द्रप्रधानः अपि महाकुम्भस्थलं सम्प्राप्य त्रिवेणीसङ्गमतटे पुण्यावगाहनं विहितवान्। पुण्यावगाहनात् पश्चात् असौ उक्तवान् यत् मातृस्वरूपाणां गङ्गा यमुना सरस्वतीनां दिव्यधाराभिः अन्विते सङ्गमस्थले पुण्यावगाहनम् अद्यतरं मदर्थं सौभाग्यप्रतिफलकम् इति। सभी के ऊपर इतना कल्याण रहा है, इतना दया रहा है। आज मैं हमारी परंपरा की अनन्य श्रद्धा के केंद्र त्रिवेणी संगम में महाकुंभ के दौरान जो 144 साल के बाद हम लोगों की सौभाग्य में आई, ना जाने कितने पीढ़ी पहले आया था और कितने पीढ़ी के बाद हमारी कोई वंशज इस सौभाग्य को प्राप्त करेगा। मैं मेरी जिंदगी का एक अत्यंत आनंदमय क्षण में, पवित्र क्षण में मैं आज पहुंचा हूं। मैं भगवान के प्रति, महाप्रभु जगन्नाथ के प्रति, माँ गंगा के प्रति, त्रिवेणी संगम के प्रति मैं नमस्कार करता हूँ। प्रयागराजे समायोज्यमाने महाकुम्भे प्रकृतिसंरक्षणपरस्य अपि भव्योत्सवस्य आयोजनं परह्यः प्रभृति अनुष्ठीयमानमस्ति। प्रकृतेः संरक्षणाय महाकुम्भे वस्तुतः भव्यमहोत्सवत्वेन त्रिदिवसीयः अन्ताराष्ट्रियपक्षिमहोत्सवः फेब्रुवरी मासस्य 16 दिनाङ्कतः नाम परह्यः प्रभृति 18 दिनाङ्कम् अर्थात् अद्य यावत् आयोज्यते। एतस्मिन् च आयोजने पक्षिणः अपि स्वकलरवमाध्यमेन महाकुम्भगतं सौन्दर्यं वर्धयन्तः दृष्टिगोचराः भवन्ति। वस्तुतः विश्वस्य अनेकस्थलेभ्यः आगताः पक्षिणः सङ्गमतटे मधुरकलरवैः महाकुम्भं मनोहरतरं कारयन्तः प्रतिभान्ति। अतः आयोजनसमित्यनुसारेण पक्षिसंरक्षणविषयिण्याः जागरूकतायाः संवर्धनोद्देश्येन सह प्रयागराज वनविभागेन अन्ताराष्ट्रियपक्षिमहोत्सवस्य एतस्य आयोजनं क्रियते इति अवधातव्यम्। कनाडादेशस्य पियर्सन अन्ताराष्ट्रियविमानपत्तने महती दुर्घटना जाता। अवतरणकाले डेल्टा एयरलाइन्स् इत्यस्य समवायस्य एकं विमानं दुर्घटनाग्रस्तं जातम्। अनेन हि विमाने उपविष्टेषु 80 यात्रिषु 18 यात्रिणः व्रणिताः सन्ति। त्रयाणां च स्थितिः गभीरा सूच्यमाना अस्ति। वस्तुतः विमानस्थलं हिममयं हि आसीत्, तस्मात् अवतरणस्थितौ विमानं तिर्यक् भूत्वा दुर्घटनाग्रस्तं जातम्। घटनायाः समनन्तरमेव आपद्दलानि साहाय्योद्धारकार्याभियाने संलग्नानि सन्ति। अनतिचिरम् एव संयुक्तराज्य अमेरिकादेशस्य नेशनल इंटेलिजेंस इत्येतस्य निदेशिका तुलसी गबार्ड इत्येषा उक्तवती प्रधानमन्त्रिणः मोदिनः संयुक्तराज्य अमेरिकादेशे स्वागतस्य दायित्वं तस्याः कृते सम्मानविषयः अस्ति। तया उक्तं यत् सा भारत-संयुक्तराज्य अमेरिकादेशयोः मध्ये मैत्रीं सुदृढां कर्तुम् उद्यता अस्ति। तुलसी गबार्ड इत्येषा एतां टिप्पणीं प्रधानमन्त्रिणः मोदिनः एक्स इति सामाजिकान्तर्जालपटले लिखितस्य सन्देशस्य प्रत्युत्तरे कृतवती। यस्मिन् सन्देशे प्रधानमन्त्री मोदी संयुक्तराज्यामेरिकादेशस्य स्वयात्रायां तया सह मेलनस्य उल्लेखनं कृतवान्। ध्येयम् एतद् यत् प्रधानमन्त्री मोदी एक्स इति सामाजिकान्तर्जालपटले लिखितवान् यत् वाशिङ्ग्टन् इत्यत्र तुलसी गबार्ड इत्येतां सम्मिल्य तदीयनियुक्तिमालक्ष्य तस्यै शुभकामनाः प्रदत्तवान्। सा सर्वदा भारत-संयुक्तराज्यामेरिकादेशयोः मैत्र्याः प्रबलसमर्थिका अस्ति इति। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।